अद्य श्रावणमासस्य प्रथमः दिवसः अस्ति, सोमवासरः अपि अस्ति। अतएव शिवस्तुतिरूपेण मङ्गलाचरणं भवेत्। कोऽपि कुर्यात्। महोदयाः भवत्सु ये केऽपि सन्ति कोऽपि कर्तुमिच्छन्ति शिवस्तुतिरूपेण चेत् कुर्वन्तु इति निवेदनम्। कोऽपि स्तुतिं कुर्यात्। सुबोध साहू। मधुलिका अस्ति, शिवस्तुतिं करोतु। कर्पूरगौरं करुणावतारं किमपि भवेत्। सुबोधः करिष्यति। न आगच्छति महोदय पठति कर्पूरगौरमेव किन्तु ध्वनिः न आगच्छति। महोदयानां ध्वनिः न आगच्छति, अहमेव करोमि इदानीं। ध्वनिः आगच्छति महोदय इदानीम्? आम्, इदानीम् आगच्छति। ध्वनिः आगच्छति। आं करोमि। विद्या प्रत्यय संयमासु विफला यत्सन्निधिस्थानतः पुंसां हस्तगता भवन्ति सहसा कारुण्यवीक्षावसा भवतु। महोदय रूपेण नागतः, तथापि भवतु। अग्रे इदानीम् इतः परम् अहम् अद्यतनीं कक्षां स्वीकर्तुम् अद्यतनस्य व्याख्यानस्य कृते महोदयान् सादरं निवेदयामि इति महोदयाः। म्यूट् करोतु भवानपि। अधुना पर्यन्तम् अस्माभिः दृष्टं यत् पञ्च अर्थप्रकृतयः भवन्ति, पञ्च अवस्थाः भवन्ति, पुनश्च द्वयोः मेलनेन सन्धेः निर्माणं भवति इति। पञ्च अर्थप्रकृतयः सन्ति बीजं, बिन्दुः, पताका, प्रकरी, कार्यं च। अर्थप्रकृतयः प्रयोजन सिद्धि हेतवः उक्ताः सन्ति। प्रयोजनं किं? फलम्। फलस्य सिद्ध्यर्थम् अर्थात् नाट्यफलस्य सिद्ध्यर्थम्। नाट्यफलस्य प्राप्तिः करोति यः अधिकारी भवति, यस्याः कथा आधिकारिकी कथा भवति, अर्थात् नायकः यः भवति। नायकस्य प्रयोजनानां सिद्ध्यर्थं पञ्च अर्थप्रकृतयः भवन्ति। पुनश्च सम्पूर्णस्य नाट्यस्य कृते
पंच अवस्था पंच स्थितयः भवन्ति। ताः स्थितयः सन्ति आरंभ, यत्नः अर्थात प्रयत्नः, प्राप्त्याशा अर्थात प्राप्तेः आशा। परन्तु आशा अस्ति अर्थात तत्र निराशा अपि कुत्रापि अस्त्येव। अतएव प्राप्त्याशा। पुनः चतुर्थी स्थितिः भवति नियताप्तिः। अधुना किं भवति? आप्तिः अर्थात प्राप्तिः नियता जायते, निश्चिता जायते। अधुना सर्वं सिद्धमस्ति, तदा प्राप्तिः अधुना सुनिश्चिता जायते। अन्ते फलागमः भवति, फलस्य प्राप्तिः भवति। इत्थं पंच अवस्थाः सन्ति। पुनः सन्धयः अपि पंच सन्ति। मुखं प्रतिमुखं गर्भ विमर्श निर्वहणं च। तर्हि अत्र अस्ति किं? धनञ्जय अनुसारः यत् यद्यपि भरतमुनिः इत्थं न कथितवान् अस्ति, नाट्यशास्त्रे भरतमुनिना इत्थं न प्रोक्तमस्ति, परन्तु धनञ्जयः इत्थं कथयति। तस्य अनुगमनं करोति एषः अतीव प्रसिद्धः यः विश्वनाथ महापात्रः, सोऽपि साहित्यदर्पणे इत्थमेव प्रतिपादयति। परन्तु अहम् उक्तवान् आसम् यत् अत्र दोषः अस्ति। भवतु, पश्चात् पुनः एकवारं तस्मिन् विषये कथयिष्यामि। तर्हि प्रथमतया अर्थप्रकृतिः अस्ति बीजम् इति। बीजम् अर्थप्रकृतिः आरम्भ अवस्था। तर्हि बीजेन सह आरम्भस्य मेलनेन यः सन्धिः भवति सः सन्धिः अस्ति मुखम् इति। तथैव बिन्दु अर्थप्रकृत्या सह यत्नावस्थायां पुनश्च ते प्रतिमुखसन्धिः जायते। गोपीचन्द् पाण्डे आगतः अस्ति, सः आम् आम् महोदय। अरे पुनः पताका अर्थप्रकृतिः अस्ति। पुनश्च तत्र प्राप्त्याशा इति अवस्था अस्ति। तेन गर्भसन्धेः निर्माणं भवति। इत्थमेव प्रकरी अर्थप्रकृतिः अस्ति। अत्र नियताप्तिः अवस्था अस्ति। अद्वयोः मेलनेन अवमर्श संधि अथवा विमर्श संधि भवति। अन्ते गत्वा कार्यार्था प्रकृतिः अस्ति। पुनः अवस्था अस्ति फलागमः। तेन निर्वहण संधि उपसंहृतिः वा जायते। अहम् उक्तवान् आसम्, तद्विषये विस्तरेण न कथयिष्यामि, यत् यत्र तत्र नाटकेषु पताका अर्थप्रकृतिः न भवति। पताका अर्थप्रकृतिः भवति अपि तु प्रकरी अर्थप्रकृतिः तु प्रायः नाटकेषु न भवति। तदा कथं समन्वयः भविष्यति? पुनश्च इत्थमपि आगच्छति यत् प्रकरी पूर्वम् आगच्छति, पताका पश्चात् आगच्छति। यथा रामनाटकेषु प्रकरी रूपेण शबर्याः वृत्तान्तः अस्ति। वृत्तान्तं पुनश्च धीवरस्य नाविकस्य कथा अस्ति। तत्तु पूर्वम् आगच्छति। सुग्रीवस्य कथा पश्चात् आगच्छति। परन्तु सुग्रीवस्य कथा पताका अस्ति, शबर्याः कथा नाविकस्य कथा प्रकरी अस्ति। तर्हि प्रकरी पूर्वम् आगता, पताका पश्चात् आगता। अतएव
प्रतिपादितः एषः सिद्धान्तः दोषपूर्णः प्रतिभाति। अतएव केचन नाट्यशास्त्रकाराः उक्तवन्तः सन्ति, तेषु नाट्यदर्पणकारः रामचन्द्र पूर्णचन्द्रः अपि अस्ति, यथा अहं स्मरामि, अन्येपि सन्ति। ते कथयन्ति यत् केवलम् अवस्थायाः आवश्यकता अस्ति सन्धेः निर्माणार्थम्। अर्थप्रकृतीनां स्थितिः भवति, विरोधः नास्ति, परन्तु सन्धीनां निर्माणे केवलम् अवस्थानाम् एव महत्त्वं जायते। तर्हि इत्थं पंच संधीनां विषये विवेचनं जातमस्ति। अधुना अत्र पश्यामः केन प्रकारेण संधि भवति। अवस्थानां विवेचनं जातमासीत्। अग्रे अस्ति अर्थ प्रकृतेः पंच पंचावस्था समन्विता यथा संख्येन जायन्ते मुखाद्याः पंच संधयः। एतस्मिन् विषये अहम् उक्तवान् एव यत् अर्थ प्रकृतेः पंचावस्था समन्विता, अर्थ प्रकृति में पंच अवस्था समन्विता जायन्ते यथा संख्येन जायन्ते, अर्थात क्रमशः एकैकेन सह एकैकस्य मेलने कृते मुखाद्याः क्रमशः पंच संधयः जायन्ते। एषः विषयः तु अहं ज्ञापितवान् एव अस्मि। अधुना प्रश्नः अस्ति यत् संधि का संधेः परिभाषा किं भवितुमर्हति। अत्र उक्तमस्ति संधेः सामान्यं लक्षणमस्ति अवान्तरार्थ संबंधः संधि एकान्वये सति। अवान्तरार्थ संबंध अवान्तर रूपेण अर्थात अंतः भिन्न भिन्न प्रकारेण अर्थाः ये भवन्ति, विषयाः ये भवन्ति, घटनाः याः भवन्ति, सर्वेषां संबंधः यदा एकत्र जायते तदा एकान्वये एकत्र सम्मिलने संधि भवति। अत्र अस्ति किं यत् बह्व्यः घटनाः जायन्ते, लघु लघु घटनाः भवन्ति, तासां घटनानां समन्वयः सन्धीयते। परन्तु केवलं लघु लघु घटनाः आगच्छन्ति तासामेव न, अपितु बृहती घटना अपि कापि अस्ति, सा घटना अपि। तर्हि इत्थम् अथवा अस्य स्पष्टीकरणम् इत्थमपि कर्तुं शक्यते यत् अर्थप्रकृतयः भवन्ति, अवस्थाश्च भवन्ति। तर्हि अर्थप्रकृत्या सह अवस्थायाः सम्बन्धः अपि सन्धि कथयितुं शक्यते, सर्वमस्ति। परन्तु मूलतः अत्र उल्लिखितमस्ति अवान्तरार्थ संबंध, अर्थात परस्परं लघु लघु याः घटनाः भवन्ति तासां संबंधे तेषां समन्वये अन्वये मतलब एकीभावे यह विषयः आगच्छति सः एव संधिः। अर्थात संधेः कस्यापि संधेः निर्माणे बह्व्यः लघु लघु घटनाः आगत्य योगदानं कुर्वन्ति। अनेन प्रकारेण संधेः निर्माणं भवति। वस्तुतः अस्ति किं संधि मध्ये किं भवति अथवा नाटके किं भवति। नाटकेषु एका
महत्वपूर्णा घटना भवति, परन्तु तस्या घटनायाः कृते लघु लघु घटनाः तु आगच्छन्ति। तर्हि ता घटना मिलित्वा पूर्णस्य नाट्यवस्तुनः निर्माणं कुर्वन्ति। तर्हि नाट्यवस्तूनां निर्माणे या लघु लघु घटनाः आगच्छन्ति तासां घटनानां यः समन्वयः भवति स एव समन्वय सन्धिः। इत्थं सन्धेः सामान्यं लक्षणम् अत्र उक्तमस्ति। अधुना यथा पूर्वमेव अहम् उक्तवान् अस्मि, पञ्चसन्धयः भवन्ति। मुख प्रतिमुखे गर्भ सावमर्शोपसंहृतिः। मुखं प्रतिमुखं गर्भ अवमर्श उपसंहृतिः च। अधुना तेषां यथा नामकरणम् अस्ति तथैव विवेचनम् अधुना आरभते। मुखं बीज समुत्पत्तिर्नानार्थ रस संभवा। मुख संधि कीदृशा? तर्हि मुखं बीज समुत्पत्तिः, बीजस्य उत्पत्तिः जायते। अत्र किं भवति? नानार्थ रस संभवा, विविधानां अर्थानां रसानां च संभवः भवति। अर्थात विविधानां अर्थानां अर्थात बारं उक्तवान् अस्मि, अर्थानां अर्थात विषयाणां। तर्हि विविधानां विषयाणां पुनश्च रसानां अर्थात सामान्य रूपेण रस इति यः शब्दः अस्ति सोऽपि ग्राह्यः भवितुमर्हति। अर्थात केवलम् एकस्यैव रसस्य उल्लेखः यदि भवेत् तदा तु एकरसता भविष्यति। वयं भोजनं कुर्मः, तत्र षड्रसात्मकम् अस्माकं भोजनं भवति। केवलं यदि मधुरम् एव भवेत् तर्हि मनः न रमते, मनः न स्वीकरोति। इत्थमेव किमपि कोऽपि एकः रसः एव भोजने भवेत् तर्हि आनन्दः नागच्छति। अतएव रसानां मध्ये मध्ये मेलनं भवेत् इति यथा सामान्ये जीवने रसानां विषये अस्ति, अर्थात षड्रसानां विषये अस्ति, तथैव संपूर्णे नाटके मध्ये मध्ये अन्येऽपि रसाः समन्विताः भवेयुः। एतस्मिन् विषये अग्रे विवेचनम् आगमिष्यति। तत्र उक्तमस्ति यत् यथा नाटकेषु एको रसङ्गीकर्तव्यः शृङ्गारो वीरेण। शृङ्गारः भवेत् अथवा वीरः मुख्यः रसः भविष्यति, परन्तु अङ्गमन्ये रसाः सर्वे अन्ये रसाः अङ्गरूपेण तत्र साहाय्यरूपेण अन्ये रसाः तत्र आगच्छन्ति। तथैव अत्रापि उक्तमस्ति यत् एकस्मिन् सन्धि मध्ये विविधा विषयाः अपि आगमिष्यन्ति, विविधानां रसानामपि समन्वयः भविष्यति। रसशब्दः सामान्यरूपेण काव्यशास्त्रे तु रसरूपेण अस्ति, परन्तु रसस्य व्यवहारः भिन्न भिन्न शास्त्रेषु भिन्न भिन्न रूपेण भवति। यथा आयुर्वेद शास्त्रे रस पदार्थस्य भिन्नः अभिप्रायः भवति। अतः रसः अर्थात सामान्यः किमपि धर्म विषये अपि रसस्य प्रयोगं कर्तुं शक्यते। इत्थं विविधा रसाः विविध रूपेण वस्तूनां
द्विवेचनं तत्र भवेत् इत्थं कस्मिन्नपि सन्धौ ले जाओ तो विविधानां विषयाणां दिखाइए विविधानां रसानां समन्वयः भवेत्। अत्र मुख्यसन्धौ किम् उक्तमस्ति यत् मुखं बीजसमुत्पत्तिः, बीजस्य उत्पत्तिः भवति। बीजं नाम किम्? बीजं नाम क्या? नामकं नामिका अर्थप्रकृति। बीजं देखो किताबा तद्विषये पूर्वमुक्तमस्ति धनञ्जयेन यत् बीजम् अर्थात् बीजरूपेण नाट्यस्य वस्तु पूर्वम् आगच्छति। तदेव बीजम् अग्रे विकासं प्राप्य अन्ते फलरूपेण आगच्छति। बीजमेव फलं जायते, अर्थात् अन्ते गत्वा यत् यत् बीजम् उक्तमस्ति वप् धातोः क्त प्रत्यये कृते उक्त इति शब्दः भविष्यति। उक्तं यथा भवति वच् इत्यस्य उक्त इति भवति तथैव वप् धातोः अक्त प्रत्यये कृते उक्तं। तर्हि बीजस्य उक्तिः, बीजस्य वपनं यदा भवति तद् बीजमेव अन्ते गत्वा फलरूपेण अस्माकं सम्मुखम् आगच्छति। अहम् उक्तवान् एव मम तु कार्यमस्ति मुद्राराक्षस नाटके, अत एव मुद्राराक्षस नाटकम् एव सर्वदैव मम मनसि आगच्छति। तत्र प्रारम्भिके अंशे चाणक्यः कथयति अथवा अगृहीते राक्षसे किमुत्खातं नन्दवंशस्य। प्रायः सर्वे मुद्राराक्षस नाटकस्य कथां किञ्चित् तु जानन्त्येव। तत्र किमस्ति यत् चाणक्यस्य साहाय्येन चन्द्रगुप्तः नन्दवंशस्य नाशं कृतवान्। अरे चन्द्रगुप्तः कथं नाशं कृतवान्? एषः चाणक्यः एव नाशं कृतवान् आसीत्, परन्तु युद्धादिकं नाभवत्। स्वबुद्धिकौशलेन एषः नन्दवंशस्य नाशं कृतवान्। नन्दवंशस्य एकः अमात्यः आसीत् यस्य नाम राक्षसः आसीत्। सः राक्षसः अतीव बुद्धिमान् आसीत्, परन्तु सः नन्दवंशस्य सेवकः आसीत्। चाणक्यः इच्छति स्म यत् एषः राक्षसः यदि चन्द्रगुप्तस्य साहाय्यं करिष्यति तदा चन्द्रगुप्तस्य शासनम् अधिकम् उत्कृष्टं भविष्यति। अत्र चाणक्यस्य उच्चः आदर्शः व्यक्तः अस्ति। अधुना किं भवति? ये विरोधिनः भवन्ति तेषां हननं भवेत्, तेषां केनापि प्रकारेण हत्या भवेत्। बहवः जनाः इत्थं हताः सन्ति। अद्यैव डॉक्टर श्यामा प्रसाद मुखर्जिनः जन्मदिवसः अस्ति। सः भाजपा इत्यस्य संस्थापकः। तस्य हत्या जाता आसीत्। कथ्यते यत् विरोधिनः हत्यां कृतवन्तः। इत्थं भवति। सः कीदृशः अद्भुतः विद्वान् आसीत्, ज्ञाता आसीत्, परन्तु तस्य हननं कृतम्। अत्र किमस्ति? चाणक्यः तु एतादृशः आसीत् यः कस्यापि हत्या तत्कृते कठिना नासीत्, परन्तु राक्षसः अतीव उत्कृष्टः बुद्धिमान् अस्ति। अत एव सः चन्द्रगुप्तस्य अपि अमात्यः भवेत्। एषा भावना तस्य मनसि अस्ति। अत एव
सः इच्छति मुद्राराक्षस नाटके एषः एव विषयः प्रतिपादितः अस्ति यत् केन प्रकारेण नन्दवंशस्य यः अमात्यः अस्ति राक्षसः सः चंद्रगुप्तस्य अमात्यरूपेण आगच्छेत्। तर्हि एतदर्थमेव चाणक्यः प्रारम्भे नाटकस्य प्रारम्भे चिन्तयति यत् अथवा अगृहीते राक्षसे किमुत्खातं नन्दवंशस्य, यावत् पर्यन्तं राक्षसः गृहीतः नास्ति तावत् पर्यन्तं नन्दवंशस्य कथं नाशः। अन्ते गत्वा किं भवति, अन्तिमे दृश्ये यत् राक्षसः आगत्य आत्मसमर्पणं करोति, पुनश्च एषः चाणक्यः कथयति यत् भवान् चंद्रगुप्तस्य अमात्यपदं स्वीकरोतु इति। तर्हि बीजरूपेण उक्तमस्ति अथवा गृहीते राक्षसे किमुत्खातं नन्दवंशस्य, अत्र बीजम् अस्ति। पुनः तदेव बीजम् अन्ते गत्वा फलं भवति यत् राक्षसः चंद्रगुप्तस्य अमात्यपदं स्वीकरोति। इत्थं यत् बीजं भवति तदेव अन्ते गत्वा नाटके फलरूपेण भवति। अनेनैव प्रकारेण नाटकानां संरचना अस्माकं नाटककारैः कृतमस्ति। मध्ये मध्ये ये नाटककाराः यथा सिद्धहस्ताः सन्ति ते नाट्यशास्त्रस्य नियमानाम् उल्लङ्घनं कृत्वा अपि कार्यं कृतवन्तः सन्ति। स्वकीयानां नाटकानां विरचनं कृतवन्तः सन्ति। सः भिन्नः विषयः अस्ति। यतोहि पुनः एकवारं कथयामि यत् पूर्वं नाटकानि अभविष्यन् तदा नाट्यशास्त्रं, परन्तु अस्माकं दौर्भाग्यं यत् पूर्वं नाट्यशास्त्रम् एव प्राप्यते ततः पूर्वं यानि नाटकानि अस्माकं देशे रचितानि आसन् तानि न मिलन्ति। अस्तु, तर्हि इत्थं बीजं किं भवति, मुखसन्धौ किं भवति, मुखं बीज समुत्पत्तिः, बीजस्य समुत्पत्तिः भवति। बीजरूपेण कथा तत्र आगच्छति, मुखसन्धौ बीजरूपेण कथा आगच्छति। तत्र नानार्थरससम्भवा, मुखसन्धौ विविधाः घटनाः विविधाः रसाः तत्र सम्मिलिताः भवन्ति। अनेन प्रकारेण मुखसन्धे जायते। अधुना अंगानि द्वादशैस्तस्य बीजारम्भ समन्वयात्। अत्र उच्यते यत् सन्धयः पञ्च, तत्र पञ्चसन्धीनां मध्ये तस्य अंगानि भवन्ति। भिन्न भिन्न रूपेण सर्वेषां सन्धीनां भिन्न भिन्न रूपेण अंगानि अपि जायन्ते। यथा अत्रैव उक्तमस्ति यत् मुखसन्धेः 12 अंगानि भवन्ति। तर्हि 12 अंगैः मुखसन्धेः समग्रता आगच्छति। मुखसन्धेः निर्माणे एतानि 12 अंगानि साहाय्यं कुर्वन्ति। परन्तु इदम् आवश्यकं नास्ति यत् सर्वाणि 12 अंगानि मुखसन्धौ सर्वत्रापि सर्वेषु नाटकेषु भवेदेव। कोऽपि नाटककारः नाट्यशास्त्रं दृष्ट्वा तु नाटकानां निर्माणं न करोति। यत्
नाट्यशास्त्रानुसारम् इत्थम् उक्तमस्ति यत् द्वादशाङ्गानि भवेयुः द्वादशाङ्गेषु इत्थम् अङ्गानि सन्ति तेषाम् अङ्गानाम् अनेन प्रकारेण अहं समन्वयं करिष्यामि तर्हि तु नाटकं नाटकं न भविष्यति तत्तु तन्नाटकं किं भविष्यति उदाहरणरूपेण भविष्यति तत्र नाटकीया तु क्षीणा भविष्यति परन्तु यदि नाटककारः नाटकस्य वस्तुनः स्थापने वैशिष्ट्यं प्रदर्शयति तत्र स्वयमेव तानि अङ्गानि आगमिष्यन्त्येव तर्हि इत्थं सन्धीनां भिन्न भिन्नतया अङ्गानि जायन्ते इत्थं पंचसन्धिषु मध्ये चतुष्षष्टिः अङ्गानि भवन्ति 64 तर्हि चतुष्षष्टिः सन्ध्यङ्गैः समन्वितं किमपि नाटकं भवति यत् नाटकं परिपूर्णं नाटकं स्यात् अत्र वस्तुतः अहं यथा कथयामि नाटकम् अर्थात् सामान्यरूपेण रूपकस्य प्रथमः यः भेदः अस्ति तदेव नाटकं नाटकं प्रायः तु नाटकानि एव सन्ति प्रकरणानि स्वल्पानि सन्ति भाणानां प्रहसनानां वीथीनां इहाम्रियाणां संवकाराणां प्राप्तिः तु बहु न्यूनरूपेण एव भवति अतएव नाटकानि एव महत्वपूर्णानि सन्ति तर्हि अत्र यद्यपि दशरूपकाणां विषये विवेचनमस्ति परन्तु सामान्यतया नाटकं यत् अस्ति अर्थात् रूपकस्य प्रथमः भेदः स एव मुख्यतया अस्माकं मनसि भवेत् इत्थं यन्नाटकं समग्रतया संपूर्णम् अस्ति अर्थात् तत्र कथा वस्तुनः विकासः तथा जातमस्ति येन समग्रता तत्र भवति तत्र समग्रतायां यदि वयं पश्यामः तदा चतुष्षष्टिः अङ्गानामपि प्राप्तिः भवितुम् अर्हति तथैव मया स्वकीय शोधकार्य काले चतुष्षष्टिः अङ्गानाम् अन्वेषणं मुद्राराक्षस नाटके कृतम् अस्ति इत्थमेव ये नाटकानां विवेचनं कुर्वन्ति नाटके शोधकार्यं कुर्वन्ति तेपि अनेनैव प्रकारेण एकम् एकं सन्ध्यङ्गम् अपि चिन्वन्तु प्रायः एतानि सर्वाणि चतुष्षष्टिः अङ्गानि मिलिष्यन्ति यदतन्नाटकं महत्वपूर्णं नाटकम् अस्ति चेत् तर्हि इत्थं चतुष्षष्ट्यङ्गानां विवेचनं नाटककारैः क्रियते अधुना नाटकेषु कथावस्तुनः विकासः इत्थं भवति यत् स्वाभाविकरूपेण एतानि चतुष्षष्टिः अङ्गानि स्वयमेव आगच्छन्ति तत्र नाटककारः प्रयत्नं न करोति परन्तु कथावस्तुनः विकासः एव इत्थं भवति यत् सर्वाणि अङ्गानि तत्र स्वयमेव आगच्छन्ति इति तर्हि मुखसन्धौ 12 अङ्गानि भवन्ति एतेषां विवेचनं विस्तरेण नाहं करिष्यामि अधुना एनम् अंशं त्यजामि अन्यथा एकैकस्य अङ्गस्य विवेचनं यदि भवेत् तदा तु बहु विलम्बः भविष्यति तथापि एकवारं किञ्चित् तु भवेत् तस्य
तस्य किञ्चित् लघुरूपम् अत्र स्थापयित्वा तदनन्तरम् अग्रे भवामि। तर्हि अङ्गानि द्वादशैतस्य बीजारम्भसमन्वयात्, बीजारम्भसमन्वयात्, बीज आरम्भसमन्वयात् च, बीजम अर्थात अर्थ प्रकृति, आरंभ अर्थात अवस्था। तर्हि बीज नामकं नामिका अर्थ प्रकृति भवेत्, आरंभ नामिका अवस्था च भवेत्। तर्हि बीजारंभ समन्वयात् अंगानि द्वादशैतस्य, एतस्य अर्थात मुख संदेह द्वादश अंगानि भवन्ति। कानि द्वादश अंगानि? तत्र नामोल्लेखः अस्ति। किमस्ति? उपक्षेपः, परिकरः, परिन्यासः, विलोभनम्, उक्तिः, प्राप्तिः, समाधानं, विधानं, परिभावना, पुनश्च उद्भेदः, भेदः, करणं च, इत्थं द्वादश भेदाः भवन्ति मुख संदेह अंगानाम्। अर्थात मुख संदेह अंग रूपेण एतानि द्वादश अंगानि भवन्ति। तर्हि एतानि द्वादश अंगानि यानि सन्ति तेषां सर्वेषां यदि वयं लक्षणं पश्यामः तदा तदनुसारं तत्र अस्माकं विवेच्यं यत् नाटकम् अस्ति तत्र अन्वेषणम् अस्माभिः करणीयं भविष्यति यत् इदं तत्त्वं तत्र अस्ति न वा। यथा उपक्षेपः, प्रथमम् अङ्गम् अस्ति मुखसन्धेः उपक्षेपः। उपक्षेपः किम्? उपक्षेपस्य परिभाषा अत्र दत्तमस्ति। बीजन्यासः उपक्षेपः। बीजस्य न्यासः, बीजस्य वपनं। यथा मया उक्तं मुद्राक्षसे यत् अथवा गृहीते किमुत्खातं नन्दवंशस्य, गृहीते राक्षसे किमुत्खातं नन्दवंशस्य, यावत् पर्यन्तं एषः राक्षसः मया न गृहीतः तावत् पर्यन्तं किमपि न अस्माभिः प्राप्तम् अस्ति। तर्हि इदम् अस्ति बीजम्। अत्र उक्तमस्ति उपक्षेपे किं भवति? उपक्षिप्त, तस्य उपक्षेपः जायते। किम् उपक्षेपः? बीजन्यासः। बीजन्यासः एव उपक्षेपः। अत्र उदाहरण रूपेण रत्नावल्याः उल्लेखः अस्ति। वस्तुतः 10 रूपकारेण रत्नावल्याः एव उल्लेखः उदाहरण रूपेण कृतः अस्ति। तर्हि अत्र मिलिष्यति। पुनः एकम् अन्यत् पश्यामः, तदनन्तरं इदं विषयम् अहं त्यक्ष्यामि, यतोहि समयः अधिकः भविष्यति अन्यथा। द्वितीयम् अङ्गमस्ति परिक्रिया। परिक्रिया मध्ये किं भवति? परिक्रिया अत्र उक्तमस्ति परिकरः। परिकरः एव परिक्रिया समानार्थक रूपेण अस्ति। अर्थात तस्य परिकरः कथयतु अर्थात परिक्रिया कथयतु एकः एव विषयः। तर्हि तद् बाहुल्यं परिक्रिया, तस्य बाहुल्यं यत् बीजरूपेण न्यस्तमस्ति बीजन्यासः, तस्यैव बाहुल्यं, तस्य किञ्चित् वर्धनं, किञ्चित् अग्रे वर्धनं भवेत्। अर्थात बीजरूपेण यद् वस्तु आगतमस्ति तस्य वस्तुनः एव किञ्चित् बहुलतया विशेष रूपेण तत्र
परिवर्तनं यदि भवति तत् अंगम परिकरः इति अथवा परिक्रिया इति। इत्थमेव भिन्न भिन्नानि अंगानि भवन्ति यथा तन्निष्पत्ति परिन्यास गुणाख्यानादि विलोभनम् इत्थम् इत्थम् यानि अंगानि सन्ति तानि अंगानि मुखसन्धौ यदा आगच्छन्ति तदा तन्नाटकम् अतीव महत्वपूर्णम् अधिकं रोचकं जायते इत्येव दशरूपके अथवा नाट्यशास्त्रेषु उक्तमस्ति। परन्तु पुनः अहं कथयामि यत् यदि कोऽपि नाटककारः अनेन रूपेण नाटकस्य निर्माणं करिष्यति यत् मया एतानि अंगानि क्रमशः दातव्यानि सन्ति तदा तन्नाटकं नाटकं न भविष्यति। तन्नाटकं तु उदाहरणानां संकलन रूपेण भविष्यति। तत्र कथाः अपि भविष्यन्ति, घटनाः अपि तथैव भविष्यन्ति, परन्तु तत्र नाट्ये शैथिल्यम् आगमिष्यति। अतएव यदि नाटककारः कुशलः अस्ति सः कथावस्तूनां यदि संयोजनं सम्यक् रूपेण करिष्यति तदा स्वयमेव एतानि अंगानि आगमिष्यन्त्येव। भवतु तर्हि इत्थं 12 अंगानि भवन्ति मुखसन्धेः कृते। अधुना प्रतिमुखसन्धिं वयं पश्यामः। अधुना बहवः विषयाः अत्र विवेच्याः सन्ति। अत्र 30 कारिका अस्ति दशरूपके। यदा मुखसन्धेः समापनं जातं तदा प्रतिमुखसन्धिः कीदृशः भवति तत्र अस्ति लक्ष्यालक्ष्ययोर्भेदस्तस्य प्रतिमुखं भवेत् बिन्दु प्रयत्नानुगमादङ्गान्यस्य त्रयोदश। अत्र अस्ति किं लक्ष्यालक्ष्ययोर्भेदः। लक्ष्यम् अलक्ष्यम् यत् फलम् अस्ति तल्लक्ष्यम्, परन्तु तत् फलम् अलक्ष्यमपि जायते। इत्थम् अस्ति किं यत् स्पष्टतया न प्रतीयते यत् यत् फलम् अस्ति तस्य फलस्य प्राप्तिः भविष्यति न वा। अधुना पर्यन्तं तु सर्वम् अलक्ष्यम् अस्ति, परन्तु लक्ष्यं तु भवेत्। लक्ष्यस्य नाशः भविष्यति तर्हि तु नाटकमेव समाप्तं भविष्यति। न, लक्ष्यमस्ति परन्तु पूर्णतया अलक्ष्यं प्रतीयते यत् केन प्रकारेण फलम् अस्माभिः प्राप्तव्यमस्ति। नायकः यः अस्ति, अधिकारी यः अस्ति, सः केन प्रकारेण फलस्य प्राप्तिं करिष्यति। एतदर्थं लक्ष्यालक्ष्ययोर्भेदः तस्य प्रतिमुखं भवेत्। तस्य उद्भेदः लक्ष्यस्य अलक्ष्यस्य च उद्भेदः माने कदापि लक्ष्यं प्रतीयते कदापि प्रतीयते यत् अलक्ष्यम् अस्ति। इदं तु फलं वयं प्राप्स्यामः एव। तर्हि एतादृशी स्थितिः भवति प्रतिमुखसन्धौ। अत्र किं भवति बिन्दु प्रयत्नानुगमात् अंगान्यस्य त्रयोदश। अत्र बिन्दु नामिका अर्थप्रकृतिः भवति, अप्रयत्न नामिक अवस्था भवति। तर्हि बिन्दु प्रयत्नानुगमात् द्वयोः मेलनेन प्रतिमुखसन्धिः जायते यस्य त्रयोदश अंगानि। तत्र उक्तमासीत् मुखसन्धौ यत् मुखसन्धेः 12 अंगानि भवन्ति किन्तु प्रतिमुखसन्धेः त्रयोदश अंगानि।
त्रयोदश अंगानि कानि कानि सन्ति तस्मिन् से उक्तमस्ति विलासः परिसर्पश्च विधूतं शम नर्मणि समश्च नर्मच शम नर्मणि अर्थात शम नर्मच तर्हि विलासः परिसर्पः विधूतं शम नर्मणि नर्म नर्मद्युति प्रगमनं विरोधः पर्युपासनम रति अर्थेह विलासः नहीं मध्ये अहं पठितवान् एव हि वज्रं पुष्पम् उपन्यासः वर्णसङ्कालिके इदं दृष्ट्वा अहमपि चिन्तितवान् यत् अत्र किम् उच्यते अस्तु पुनः एकवारं पश्यामः विलासः परिसर्पः विधूतं शम नर्म नर्मद्युते प्रगमनं निरोधः पर्युपासनम् अभवत् वज्रं पुष्पम् उपन्यासः अन्ते वर्णसङ्ख्या इत्थं त्रयोदश अङ्गानि भवन्ति प्रतिमुक् यथा चिन्तयतु विलासः तत्र रत्यर्थेः विलासः स्यात् रत्यर्थस्य इह इह अर्थात् इह अभिलाषा इच्छा इह तर्हि रत्यर्थस्य इह विलासः इत्थं विलासः भवति पुनः परिसर्पणं किं भवति अथवा अनुसर्पणं दृष्टनष्टस्य अनुपसर्पणं दृष्टं नष्टं च वस्तु दृष्टम् अभवत् इत्थं प्रतीतिः अभवत् यत् यत् नाट्यफलम् अस्ति तस्य प्राप्तिः भविष्यति परन्तु तस्मिन्नेव अग्रिमक्षणे नष्टं जायते सा वस्तु नष्टं जायते तर्हि इत्थं या स्थितिः आगच्छति तस्मिन् नाट्यङ्गे सन्ध्यङ्गे यद् भवति तदेव अनुसर्पणम् अनेन प्रकारेण त्रयोदश अङ्गानि प्रतिमुक्सन्धौ विवेचितानि सन्ति अधुना अद्य इदं सर्वं समापयामि यतोहि अग्रे बहु विशिष्टं सर्वमस्ति यथा अन्ते वर्णसंहारः पञ्चत्रिंशत् कारिकायामस्ति चातुर्वर्ण्योपगमनं वर्णसंहारिष्यते तत्र चतुर्णां वर्णानाम् आगमनं भवति इत्थं तृतीयः सन्धिः अस्ति गर्भसन्धिः गर्भस्तु दृष्टनष्टस्य बीजस्यान्वेषणं द्वादशाङ्गः तथा स्यात् भवा स्यात् प्राप्तिसम्भवः अत्र अस्ति गर्भसन्धौ किं भवति दृष्टनष्टस्य बीजस्य अन्वेषणं दृष्टनष्टस्य बीजस्य बीजं दृष्टमासीत् पुनः तस्य नाशनमपि दृश्यते अर्थात् बीजम् अस्माभिः उक्तमस्ति तत् बीजं किञ्चित् कालानन्तरं वयं गच्छामः एकवारं दृष्टं यत् इदं तु बीजं भूमितः अङ्कुरितम् अस्ति परन्तु अग्रिमे दिवसे गच्छामः प्रतीयते यत् तत्र अङ्कुरणं तु नास्ति तस्मिन् समये स्पष्टता न भवति परन्तु पुनः वयं बीजस्य अन्वेषणं कुर्मः यत् नहि अत्र अङ्कुरितम् अस्ति तथैव
गर्भसन्धौ भवति यत् बीजं यत् भवति तद् बीजं किञ्चित् दृश्यमानं जायते। तर्हि द्वादशाङ्गः एषः सन्धि गर्भसन्धि तत्र द्वादशाङ्गानि भवन्ति। पताका स्यान्नवा अत्र अनेन इत्थमस्ति यत् पताका स्यान्नवा पताका न भविष्यति तथापि गर्भसन्धि भविष्यति। अत एव एषः अपि स्वीकरोति यत् पताकायाः आवश्यकता भवति। तत्र कानि कानि अङ्गानि सन्ति तर्हि अभूताहरणं मार्गः रूपम् उदाहरणं क्रमः संग्रहः अनुमानं तोटकम् अधिबलम् उद्वेगः सम्भ्रमः आक्षेपश्च इत्थं द्वादश अङ्गानि भवन्ति गर्भसन्धे। समापयामः। अग्रे इत्थमेव विमर्शसन्धि अथवा अवमर्शसन्धि अस्ति। अवमर्शसन्धि 43 कारिकायाम् अस्ति। क्रोधे नावमृशेत् यत्र व्यसनात् वा विलोभनात् गर्भनिर्भिन्न बीजार्थ सोमर्श इति स्मृतः। क्रोधे न अवमृशेत् यत्र क्रोधे न अवमृशेत् ज्ञापयेत् तस्य बोधः भवेत् यत्र व्यसनात् वा विलोभनात् व्यसनेन विलोभनात् वा प्रलोभनेन वा गर्भनिर्भिन्न बीजार्थ गर्भे निर्भिन्न बीजार्थ गर्भे गर्भसन्धौ बीजं निर्भिन्नम् आसीत् सः अद्य आगच्छति। तर्हि अस्य कति तस्यापि 13 भेदाः सन्ति। तत्र अपवादः संकेतः विद्रवः द्रवः शक्तिः द्युतिः प्रसंगः व्यवसायः विरोधनं प्रलोचना विचलनम् आदयः च। अनेन प्रकारेण विमर्शसन्धौ 13 अङ्गानि जायन्ते। अन्ते अस्ति निर्वहन सन्धि 48 कारिकायां बीजवन्तो मुखाद्यर्था विप्रकीर्णा यथा यथम ऐक्यार्थमुपनीयन्ते यत्र निर्वहनम् तत् निर्वहणे अर्थात् उपसंहारे किं भवति बीजवन्तो मुखाद्यर्था बीजतः आरभ्य ये विषयाः विप्रकीर्णा आसन् यत्र तत्र विकीर्णाः आसन् ते अत्र शनैः युक्ताः दृश्यन्ते ऐक्यार्थमुपनीयन्ते ऐक्यरूपेण ये एकत्रीभूय आगच्छन्ति तत्र निर्वहन सन्धि भवति। अर्थात् निर्वहन सन्धौ किं भवति सर्वे विषयाः आगत्य एकस्य अर्थस्य मुख्यतया प्रतिपादनं कुर्वन्ति यत् फलं बीजरूपेण उक्तमासीत् तस्य फलस्य प्राप्तिः अत्र गत्वा सर्वेपि विषयाः संगृहीताः जायन्ते। अतएव निर्वहन सन्धौ सर्वेपि विषयाः उपसंहृति रूपेण आगच्छन्ति। अस्य अंगानि भवन्ति 14। निर्वहन सन्धौ 14 अंगानि भवन्ति। सन्धि विबोधः ग्रथनं निर्णयः परिभाषणं प्रसादः आनन्दः समयः कृतिः भाषणम् उपगूहनं पूर्वभावः उपसंहारः प्रशस्तिश्च इत्थं 14 अंगानि जायन्ते। समग्रतया मेलनेन
आहत्य चतुष्षष्टिः अंगानि संधिनां जायन्ते। इत्थं चतुष्षष्ट्यङ्गैः युक्तं यत् नाटकं भवति तन्नाटकम् एव महत्वपूर्णं नाटकं भवति इति अत्र प्रतिपादितमस्ति। एषः विषयः एकैकस्य विवेचनं यदि वयं कर्तुं आवश्यकता भविष्यति, अतएव संक्षेपेण अहम् उक्तवान्। अग्रे अन्ये बहवः विषयाः सन्ति, तेषां विवेचनं भविष्यति। अस्तु, यदि कोऽपि प्रश्नः स्यात् तर्हि भवेत्, अथवा यदि भवन्तः चिन्तयन्ति यत् सर्वं एकैकस्यापि उल्लेखः भवेत् तर्हि तदपि तत्तु बहु कठिनं नास्ति। भवतु, यदि कोऽपि प्रश्नः। केषाञ्चन मनसि कोऽपि प्रश्नः स्यात्? स्वयं कश्यप नमो नमः महोदय। कथयतु। अद्य अहमपि न जानामि स्म अङ्गानि विषये। वस्तुतः 64 अङ्गानि यदि भवन्ति चेत् उत्तमं नाटकम् इति अद्य अहं ज्ञातवान्। धन्यवादः। वस्तुतः शास्त्रस्य ज्ञानं यावत् पर्यन्तं न भवति तावत् पर्यन्तं तु अस्माभिः अपि बहूनि शास्त्राणि एतादृशानि सन्ति येषां ज्ञानं नास्ति तर्हि नास्ति एव। यावत् पर्यन्तं तावत् पर्यन्तं तस्मिन् विषये वयं न जानीमः। इत्थमेव भवति। अस्तु, नहि यदि 64 अंगानां विवेचनं यदि भवन्तः चिन्तयन्ति तदा सर्वेषाम् अंगानां विवेचनं कर्तुं शक्यते। सोदाहरणमपि अत्र अस्ति, परन्तु स्वयमेव भवन्तः सर्वे पठन्तु। तत्र समयः न अतिवाहनीयः, यतोहि बहवः विषयाः अग्रे विवेच्याः सन्ति। भवतु। अन्यः कोऽपि किञ्चित् वक्तुम् इच्छति? भवतु, शान्तिपाठं करोतु। सर्वे विद्वांसः सन्ति, सर्वे ज्ञातवन्तः एव। मलिका महोदय किञ्चित् वक्तुम्। महोदय, आधुनिके नाटके अपि सम्भवः भवति किम्? एतानि सन्ध्यङ्गानि अवस्थानि बहूनि अङ्गानि सन्ति। आधुनिके नाटके भवति किम्? अन्वेषणं करणीयम्। अन्वेषणं करणीयम्। शोधकार्यं किं भवति? शोधकार्ये सम्प्रति चिन्तयन्तु। इदं तु अस्माकं भारतीयं नाट्यशास्त्रम् अस्ति, परन्तु पाश्चात्य नाट्यशास्त्र दृष्ट्या अस्माकं नाटकानामपि विवेचनम् अधुना प्रचलति। यत् शास्त्र दृष्ट्या अभिज्ञान शाकुन्तल नाटकस्य समीक्षणं, मालविकाग्निमित्रस्य समीक्षणं, उत्तररामचरितस्य समीक्षणम् इत्थमपि कर्तुं शक्यते। अधुना तु इत्थमपि प्रचलति यत् 64 संध्यङ्ग दृष्ट्या रघुवंशस्य समीक्षणम् एषः अपि विषयः अस्ति। अथवा कस्यापि महाकाव्यस्य विवेचनं। तत्र 64 अङ्गानि, यतो 64 अङ्गानि कानि सन्ति? कथा वस्तुना विकासः कथं भवति, विकासस्य प्रक्रिया कीदृशी भवेत्, कथा
कापि कथा कथं विकसिता भवेत् तर्हि विकासक्रमे एते विषयाः स्वयमेव आगमिष्यन्ति। अतएव न केवलं नाटकानां विवेचनं समीक्षणम् अपि तु महाकाव्यानां समीक्षणं कर्तुं शक्यते अनेन प्रकारेण। अथवा विदेशे यानि नाटकानि सन्ति तेषां नाटकानां विवेचनमपि भारतीयनाट्यशास्त्रदृष्ट्या एते विषयाः सन्ति। आम् महोदय। भवतु उत्तमः प्रश्नः आसीत्। अहं शान्ति पाठरूपेण कर्पूर गौरं करिष्यामि। भवती तु अहं तु पूर्वमेव उक्तवान् आसम्। वासरः अस्ति श्रावणमासस्य प्रथमः दिवसः। कर्पूर गौरं करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। ओम शांति शांति शान्तिः। सम्यक् गीत माध्यमेन भवती कृतवती। शोभनम्। तर्हि पुनः श्वः मिलामः किञ्चित् अग्रे सरामः। आं महोदय। नमो नमः महोदय। नमो नमः नमो नमः महोदय, प्रणमामि। अर्पिता चटर्जी महोदया, इदानीं कक्षा समाप्ता जाता। श्वः 5 वादनात् एव भवती भवतु।